श्रीरामरक्षास्तोत्रम्। अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमान् हनुमान् कीलकं श्रीरामचन्द्रप्रीत्यज्ये रामरक्षास्तोत्रजपे विनियोगः। ध्यानं ध्यायेदाजानुबाहुं धृतसरधनुषं बद्धपद्मासनस्थं पीतं वासोपसानं नवकमलदलस्पद्दिनेत्रं प्रसन्नं वामांकारूढसीतामुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरजटामण्डलं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसा महापातकनाशनं जात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामकुटमण्डितं सासितोणदनिर्बाणापाणिनक्ताञ्जरान्तकं स्वलीलया जगत्रातं आविर्भूतमजं विभुं रामरक्षां पटे प्राज्ञपापग्निं सर्वकामदां शिरो मे राघवः पातु पालं दशरथात्मजः कौसल्ययो दृशो पातु विश्वामित्रप्रियश्रुति घ्राणं पातु मकत्राता मुखं सौमित्रिवत्सलः जिह्वां विजानिधिः पातु कण्ठं भरतवन्दितः स्कन्दौ दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्नजितो मज्जं पातु करध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशकटिः पातु शक्तिनी हनुमत्प्रभुः ऊरू रघुत्तमः पातु रक्षकुलविनाशकृतो जाननी सेतुकृत् पातु जङ्गे दशमुखान्तकः पादौ विभीषण श्रीदः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षाय सुकृती पठेत् सचराय सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमाचारिणः छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरान् नरो न लिप्यते पापे भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यत्कण्ठे धारयेत् तस्या करस्था सर्वसिद्धयः वज्रभञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान्यदा स्वप्ने रामरक्षामिमां हरः तदा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां विरामः सकलापदाम् अभिरामश्रीलोकानां राम श्रीमान् सनप्रभुः तरुणौ रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाजिनाम्बरौ फलमूलसिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्येतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकुलानिहांतारौ त्रायेतां नो रघुत्तमौ आत्तसज्जधनुषा विसस्पृशा वक्षया सुगनसङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणौ अग्रतः पदि सदैव गच्छतां सन्नद्धः कवची खड्गी चापबाणधरो युवा गस्यन्मनोरथान्मश्च राम पातु स लक्ष्मणः रामो दाशरथिस्सूरो लक्ष्मणानुचरो बलिं काकुस्थपुरुषः पूर्ण कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेश पुराणपुरुषोत्तमः जानकीवल्लभ श्रीमान् अप्रमेयपराक्रमः इच्छेतानि जपे नित्यं मद्भक्तश्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं सुमन्तिनाम दिव्येन ते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुस्थं करुणान्नवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सच्चसन्दं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम वरदाग्रज राम राम श्रीराम राम रणकर्कस राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वचसा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र शरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रौ दयाळु रान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणौ यस्य वामे च जनकात्मजा परतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं पातात्मजं वानरयोधमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजं तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामुपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भज्जनं भवबीजानां मज्जनं सुखसम्पदां तज्जनं यमदूतानां राम रामेति गज्जनं रामो राजमणः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचर्षमो रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतमे भो राम मामुद्रा श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने
శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామవరాననే. ఇది శ్రీ బుధకౌశికముని విరచితం శ్రీరామరక్షాస్తోత్రం సంపూర్ణం.